ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ನಾನು ನಿನ್ನೆಯೇ ಹೇಳಿದ ಹಾಗೆ ಇವತ್ತು ಹೋಳಿ ಹುಣ್ಣಿಮೆಯನ್ನು ಆಚರಿಸಲಾಗುತ್ತದೆ. ಈ ಹುಣ್ಣಿಮೆ ಪುಷ್ಯ ನಕ್ಷತ್ರದಲ್ಲಿ ಬಂದಿದೆ ಮತ್ತು ಇವತ್ತು ಸಿಂಹರಾಶಿ ಹಾಗೂ ಕನ್ಯಾ ರಾಶಿಯ ಸಂಯೋಗವಿದೆ. ಇಂದು ಧನಲಾಭ ಪಡ್ಕೊಳ್ಳಿಕ್ಕೆ ಶುಭ ದಿನ. ಹಾಗಾಗಿ ಇಂದು ನಾವು ಅಗ್ನಿಪುರಾಣದಿಂದ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ಅಂದರೆ ಲಕ್ಷ್ಮಿ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರವನ್ನು ಇಂದ್ರದೇವರು ಪುಷ್ಕರ ಮುನಿಗಳಿಗೆ ಹೇಳಿದ್ದು. ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀಮಂತ್ರ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಾಯಂಕಾಲದ ಸಮಯದಲ್ಲಿ ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ ಅಪಾರ ಸಂಪತ್ತು ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ವ್ಯಾಪಾರದಲ್ಲಿ ಅಪಾರ ಧನಲಾಭವಾಗ್ತದೆ. ಲಕ್ಷ್ಮೀ ತಾಯಿ ಸದಾ ನಮ್ಮ ಮನೆಯಲ್ಲಿ ಸ್ಥಿರವಾಗಿ ನೆಲೆಸ್ತಾರೆ. ಸಿರಿ ಹಾಗೂ ವೈಭವ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ ಮತ್ತು ಜಯಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಇವತ್ತು ಬೆಳಿಗ್ಗೆ ಬೇಗ ಎದ್ದು ತುಳಸಿ ತಾಯಿಯ ಬಲಗಡೆ ತುಪ್ಪದ ದೀಪವನ್ನು ಹಚ್ಚಿ. ತುಪ್ಪದ ದೀಪ ಹಚ್ಚಿದ ನಂತರ ಈ ವಿಡಿಯೋದಲ್ಲಿ ನಾನು ಮುಂದೆ ಹೇಳುವ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ. ತುಪ್ಪದ ದೀಪ ಹಚ್ಚುವ ಮುಂಚೆ ಮನೆಯ ಹೊರಗಡೆ ರಂಗೋಲಿಯನ್ನು ಹಾಕಿ. ಸಾಯಂಕಾಲದ ಸಮಯದಲ್ಲಿ ಲಕ್ಷ್ಮೀ ಮಾತೆಗೆ ತುಪ್ಪದ ದೀಪ, ಅಗರಬತ್ತಿ ಹಚ್ಚಿ ಮತ್ತು ತುಪ್ಪ ಉಪಯೋಗಿಸಿ ಆರತಿ ಮಾಡಿ. ಆರತಿ ಮಾಡಿದ ನಂತರ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಮುಂದೆ ಹೇಳಿದ ಮಂತ್ರವನ್ನು ಕೇಳಿ. ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ಒಂದು ಮುಖ್ಯ ಸೂಚನೆ. ನಿಮಗೆ ನಿಮ್ಮ ಸಮಸ್ಯೆಗಳಿಗೆ ಕಡಿಮೆ ಖರ್ಚಿನಲ್ಲಿ ಯಾವುದೇ ದೊಡ್ಡ ದೊಡ್ಡ ಪೂಜೆ ಇಲ್ಲದೆ, ಕಾಸ್ಟ್ಲಿ ನವರತ್ನವಿಲ್ಲದೆ, ಸಿಂಪಲ್ ಮಂತ್ರ, ರುದ್ರಾಕ್ಷಿ, ಸಿಂಪಲ್ ದಾನ ಹಾಗೂ ದೇವಸ್ಥಾನಕ್ಕೆ ಹೋಗಿ ನಿಮ್ಮ ಸಮಸ್ಯೆಗಳಿಗೆ ಪರಿಹಾರ ಬೇಕಂದ್ರೆ ನಿಮ್ಮ ಹೆಸರು, ಡೇಟ್ ಆಫ್ ಬರ್ತ್, ಹುಟ್ಟಿದ ಸ್ಥಳ, ಹುಟ್ಟಿದ ಸಮಯ ಹಾಗೂ ಸಮಸ್ಯೆಯನ್ನು ಡಿಸ್ಕ್ರಿಪ್ಷನ್ ಬಾಕ್ಸ್ ಹಾಗೂ ಕಮೆಂಟ್ ಬಾಕ್ಸಲ್ಲಿ ಕೊಟ್ಟಿರುವ ನಂಬರಿಗೆ ವಾಟ್ಸಪ್ ಮಾಡಿ. ಕಾಲ್ ಮಾಡಲಿಕ್ಕೆ ಹೋಗಬೇಡಿ, ಯಾರೂ ರಿಸೀವ್ ಮಾಡುವುದಿಲ್ಲ. ಹಾಗಾಗಿ ನೀವು ಮೆಸೇಜ್ ಮಾಡಿದ ನಂತರ ನಿಮ್ಮ ಸಮಸ್ಯೆಗೆ ಅನುಗುಣವಾಗಿ ನೀವು ಸ್ವಲ್ಪ ಫೀಸ್ ಕೊಡಬೇಕಾಗ್ತದೆ. ಫೀಸ್ ಕೂಡ ತುಂಬ ಕಡಿಮೆ ಇರ್ತದೆ. ನಂತರ 2 ದಿನಗಳ ಒಳಗೆ ನಿಮಗೆ ನಿಮ್ಮ ಸಮಸ್ಯೆಗೆ ಪರಿಹಾರವನ್ನು ಕೊಡಲಾಗುತ್ತದೆ. ನಮ್ಮ ಹೆಸರಲ್ಲಿ ಯಾರಾದರೂ ಟ್ವಿಟರ್, ಇನ್ಸ್ಟಾಗ್ರಾಮ್ ಅಥವಾ ಫೇಸ್ಬುಕ್ಕಲ್ಲಿ ಹಣ ಕೇಳಿದರೆ ಯಾರಿಗೂ ಹಣ ಕಳಿಸಬೇಡಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಹೋಲಿಕಾಳಿಗೆ ವರ ಕೊಟ್ಟವರು ಯಾರು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ ಬ್ರಹ್ಮದೇವರು. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಬುಲ್ಯಾ ನಾಯ್ಕ್. ಬುಲ್ಯಾ ಅವರೇ, ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಹೋಲಿಕಾ ಯಾರ ಸಹೋದರಿ? A Hiranyaksha, B Hiranyakashipu, C ಇಬ್ಬರ ಸಹೋದರಿ, ಡಿ ರಾವಣ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ನಾವು ಹೋಳಿ ಹುಣ್ಣಿಮೆ ವಿಶೇಷ ಇಂದ್ರಕೃತ ಶ್ರೀಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಶ್ರೀಯೇ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ರಾಜ್ಯಲಕ್ಷ್ಮೀ ಸ್ಥಿರತ್ವಾಯ ಯಥೇಂದ್ರೇಣ ಪುರಾ ಶ್ರಿಯಃ ಸ್ತುತಿಃ ಕೃತಾ ತಥಾ ರಾಜೌ ಜಯಾರ್ಥಂ ಸ್ತುತಿಮಾಚರೇತ್ ಶ್ರಿಯಮುನೀಂದ್ರ ಪದ್ಮಾಕ್ಷೀಂ ವಿಷ್ಣು ವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ರಾಜ್ಯಲಕ್ಷ್ಮೀ ಸ್ಥಿರತ್ವಾಯ ಯಥೇಂದ್ರೇಣ ಪುರಾ ಶ್ರಿಯಃ ಸ್ತುತಿಃ ಕೃತಾ ತಥಾ ರಾಜೌ ಜಯಾರ್ಥಂ ಸ್ತುತಿಮಾಚರೇತ್ ಶ್ರಿಯಮುನೀಂದ್ರ ಪದ್ಮಾಕ್ಷೀಂ ವಿಷ್ಣು ವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ರಾಜ್ಯಲಕ್ಷ್ಮೀ ಸ್ಥಿರತ್ವಾಯ ಯಥೇಂದ್ರೇಣ ಪುರಾ ಶ್ರಿಯಃ ಸ್ತುತಿಃ ಕೃತಾ ತಥಾ ರಾಜೌ ಜಯಾರ್ಥಂ ಸ್ತುತಿಮಾಚರೇತ್ ಶ್ರಿಯಮುನೀಂದ್ರ ಪದ್ಮಾಕ್ಷೀಂ ವಿಷ್ಣು ವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ರಾಜ್ಯಲಕ್ಷ್ಮೀ ಸ್ಥಿರತ್ವಾಯ ಯಥೇಂದ್ರೇಣ ಪುರಾ ಶ್ರಿಯಃ ಸ್ತುತಿಃ ಕೃತಾ ತಥಾ ರಾಜೌ ಜಯಾರ್ಥಂ ಸ್ತುತಿಮಾಚರೇತ್ ಶ್ರಿಯಮುನೀಂದ್ರ ಪದ್ಮಾಕ್ಷೀಂ ವಿಷ್ಣು ವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ರಾಜ್ಯಲಕ್ಷ್ಮೀ ಸ್ಥಿರತ್ವಾಯ ಯಥೇಂದ್ರೇಣ ಪುರಾ ಶ್ರಿಯಃ ಸ್ತುತಿಃ ಕೃತಾ ತಥಾ ರಾಜೌ ಜಯಾರ್ಥಂ ಸ್ತುತಿಮಾಚರೇತ್ ಶ್ರಿಯಮುನೀಂದ್ರ ಪದ್ಮಾಕ್ಷೀಂ ವಿಷ್ಣು ವಕ್ಷಸ್ಥಲಸ್ಥಿತಾಂ. ರಾಜ್ಯಲಕ್ಷ್ಮೀ ಸ್ಥಿರತ್ವಾಯ ಯಥೇಂದ್ರೇಣ ಪುರಾ ಶ್ರಿಯಃ। स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्। राज्यलक्ष्मी स्थिरत्वाय यथेन्द्रेण पुरा श्रियः स्तुतिः कृता तथा राजौ जयार्थं स्तुतिमाचरेत्। श्रियमुनीन्द्रपद्माक्षीं विष्णुवक्षस्थलस्थिताम्।